ओम नमो भगवते वासुदेवाय श्रीकृष्ण परमात्मने नमः। हरि ओम। अथ दशमोऽध्यायः। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमोदयः मन्वन्तरे शानुखास्ता निरोधो मुक्तिराश्रयः दश अस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्गपौरुषस्मृतः स्थितिवैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्मः उदयः वासनाः अवतारानुचरितं हरिश्चास्यानुवर्तिनां सतामीशकथा प्रोक्ताः नानाख्यानोपबृंहिताः निरोधोऽस्यानो शयनमात्मनः शक्तिभिः मुक्तिर्हित्वान्यतारूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवादिदैविकः यस्त्रो भयविच्छेदः पुरुषो ह्यादिभौतिकः एकमेकतराभावे यदा नोपलभामहे त्रितयं तत्र वयो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ च विनिर्गतः आत्मनो यन्मन्विच्छन् पोस्त्राक्षी शुचिः तास्ववात्सयेत स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदा पुरुषोद्भवा द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षयाम् एको नानात्ममन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्यमयं देवो मायया व्यसृजत् त्रिधा अधिदैवमदाध्यात्ममधिभूतमिति प्रभुः यतैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सको बलं जज्ञे ततः प्राणो महानसुः अनुप्राणन्ति यं प्राणः प्राणन्तं सर्वजन्तुषु आपनन्तमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपताक्षुत्रुन्धन्तरा जायते प्रभो पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यताम् मुखस्थालुभिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योदिगां गम्यते विवक्षोर्मुख्यते भूम्नो वह्निर्वार्घव्याहृतं तयो जले वै तस्य सुचिरं निरोधः समजायत नासिके निरभेद्येतां दोदूयति नभस्वति
तत्र वायुर्गन्धवहो घ्राणो नासी जिगृक्षतः यदात्मनि निरालोकमात्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिगृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः वस्तुनो मधुकाठिन्या लघुर्वो षण्शीततां जिगृक्षस्त्वङ्गनिर्भिन्ना तस्यां रोममहीरुहः तत्र चान्तर्बहिर्वातस्त्वच्चालब्धगुणावृतः हस्तौरुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयं गतिं जिगीषतः पादौ रुरोहाते बिकामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्म विक्रियते नृभिः निरभिद्यत शिशनो वै प्राज्ञानन्दा मृतार्तिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमूलं निरभिद्यत वैगुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसीसृप्सो पुरपरिपुर्या नाभिद्वारमपानतः तत्रापनस्ततो मृत्युः पृथक्वमुभयाश्रयम् आदित्यसोरन्नपानानां मासान् कुक्षयन्त्र नाडयः नद्यः समुद्राश्च तयोस्तुष्टिपुष्टिस्तथाश्रये आत्ममायं हृदयं निरभिद्यत ततो मनस्ततश्चन्द्र सङ्कल्पकाम एव च त्वक्चर्ममांसरुधिर मेदो मज्जास्ति धातवः भूम्यप्तेजो मया सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकाणीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलं ते व्याकृतं मया मह्यादेभिश्चावरणे अष्टाभिर्बहिरावृतम् अतः परं सूक्ष्मतममव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमूनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टिविपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपदृक् नामरूपक्रिया दत्ते सकर्मा कर्मकः परः प्रजापतिन्मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याद्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मात्रो रक्षपिशांशाश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहान् अपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपः सरीसृपान्
दिवि द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला मिश्रा कर्मणां गतयस्विमाः त्वं रजस्तमयिते तिस्रसुरनृनारकाः तत्राप्यैकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपदृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेतं भावेन हि परं द्रष्टुम् अर्हन्ति सूरयः नास्य कर्माणि जन्मादौ परस्यानो विधीयते कर्तृत्वप्रतिषेधार्थं मायायारोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः साधारणो यत्र सर्गा प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहां यथा पुरस्ताद्व्याख्यास्ये पार्मां कल्पमतो शृणु। शौनक उवाच यदाहो नो भवान् सूत शता भागवतोत्तमः चचार तीर्थानि भूवस् त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्म संश्रितः यत्वा स भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहीणस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन्महामुनिः तद्वोभिदधास्ये शृणुत राज्ञः प्रश्नानुसारतः। इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसहस्र्यां परमहंसायां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः। इति द्वितीयस्कन्धः समाप्तः। हरि ओं तत्सत्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।